हरि ओम श्रीमद् भगवत गीता अध पंचदशोऽध्यायः श्री भगवान वाच ऊर्ध्वमूलमतश्चाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अदर्शोऽध्वं प्रसृतास्तस्य शाखा गुणप्रवृत्ता विषयप्रवालाः अदर्शमूलान्यनुसन्ततानि कर्मान् पन्दीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादेन च सम्प्रतिष्ठ अश्वत्थमेन सुविरूढमूलम् असङ्गशस्त्रेण धृतेन चित्वा ततः पदं तत् परमार्गतव्यं यस्मिन् गतानि वर्तन्ते भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृतापराणि नमस्ते I am Mahati and I did 15 chapter Srimad Bhagavad Gita slokas.